प्रणम्य शिरसा देवं गौरीपुत्रं विनायकं भक्तवासं शौरे नित्यं नायुकामत्र सिद्धये प्रथमं वक्रतुण्डश्च एकदन्तं द्वितीयकं तृतीयं कृष्णपिङ्गाक्षं गजवक्त्रं चतुर्कं लम्बोदरं पञ्चमं च षष्ठं विकटमेव च सप्तमं विग्रराजेन्द्रद्रुमवर्णं ततष्कं नवं बालचन्द्र च दशमं तु विनायकम् एकदशं गणपतिं द्वादशं तु गजाननं द्वादशैतानि नामानि त्रिसन्ध्यं य पठेन न च विघ्नभयं तस्य सर्वसिद्धिकरं प्रभु विद्यार्थी लभते विद्यां धनार्थी लभते धनं पुत्रार्थी लभते पुत्रां मोक्षार्थी लभते गतिं जपेत् गणपतिस्तोत्रं षड्मिमासे फलं लभेत् सवस्तरेण सिद्ध च लभेत् अनादर संशय अश्मभ्यो ब्राह्मणे वश्च लिखिताय समर्पयेत् तस्य विद्या भव सर्वगणेशस्य प्रसाद